वाणी ते नमो नमः दुर्गाय दुर्गपाराय साराय सर्वकारिण्ये ख्याते तथैव कृष्णाय धूम्राय सततं नमः अतिसौम्याच रौद्राय नतातस्ते नमो नमः नमो जगत्प्रतिष्ठाय देव्यै कृत्ये नमो नमः या देवी सर्वभूतेषु विष्णुमाये शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेति विधीयते नमस्तस्यै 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 नमो नमः देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु रूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् इष्टा त्रिभूतानां चाक्लेशया भूतेषु तमस्तस्य व्याप्ते देव्यै नमो नमः इति रूपेण या कृष्णमेतद्व्याप्यन्ता जगत् नमस्तस्यै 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 नमो नमः पूर्वपेटसंशया तथा सुरेन्द्रेण दिनेषु सेविता करोतु सा न शुभहेतुरीश्वरी शुभानि भद्राणि भ्यन्तु चापदः तासां प्रतं चोदतुतैततापितैरस्माभिरीशा च सुरैर्नमस्यते याजस्मता दक्षिणमेवन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ओम उवाच एवं तवाभियुक्तानां देवानां तत्र पार्वती साब्रवीतां सुरां सुब्रोर्भवद्भिस्तूयतेऽत्र का शरीरकोशश्चास्यासभूतावीक्षिवा स्तोत्रममेतत्क्रियते शुम्भदैत्यरागतैः देवैः समेते समरे शुम्भेन पराजितैः शरीरकोशादित्यस्याः पार्वत्याः हस्ताम्बिका कौशिकेति समस्तेषु तो लोकेषु गीयते तस्यामिर्गतायां तु कृष्णाभूत्सापि पार्वती कालिकेति समाख्याता हिमाचलगताश्रया ततोऽम्बिकां परं रूपं बिभ्राणां सुमनोहरं तदश्चण्डो मुण्डश्च भृत्यो शुम्भशुम्भयोः ताभ्यां शम्भाय चाख्यातसातीव सुमनोहरा काप्यास्ते श्रीमहाराज भासयन्ति हिमाचलं नैमतादृक्पचिद्रूपं दृष्टं केतुत्तमं ज्ञायतां कापि सौ देवी विख्यतां चासुरेश्वरा साधु तिष्ठति दैत्ये दतां भवान् दृष्टुमर्हति यानि रत्नानि मणयोगजाश्वादीनि वै प्रभो त्रैलोक्ये समस्तानि साम्प्रतं भान्ते गृहे ऐरावतसमानीतो वज्ररत्नं पुरन्दरात् पारिजाततरुश्चायं तथैवोच्चैश्रवायः विमानमो संयुक्तमेतत्कृतेङ्गणे रत्नभूतयानीतं विदासीद्वेषोद्धतं निथिरेशमापद्मसमानीतो गणेश्वरात् पिञ्जल्किनीतदोचाद्रिमालामं गजां छत्रं देवानङ्गे हे काञ्चनत्रातिष्ठति तथायं चन्दनवरो यः पुरासीत् प्रजापतेः मृत्योर्क्रान्तदानामाशक्ति जाताश्च समस्ता रत्नजातयः वह्निरपि ततो दुभ्योऽग्निशोचे च वाससि एवं दैत्येन रत्नानि समस्तानि यार्तानि ते प्रियत्नमेषा कल्याणि तया कस्मान् न गृह्यते ऋषिरुवाच विषम्येत प्रेषयामास सुग्रीवं दूतं देव्यामासुरम् इति चेत् च वक्तव्यासागता वचनान् मम यथा चाभ्ये सम्प्रीत्या
ताञ्जदेवी तप्राश्लक्षणं मधुरया गिरा दूतोवाच देवी दैत्येषु भक्तैलोक्ये परमेश्वरः दूतोऽहं प्रेषितस्तेन दत्तकार्यमिहागतः अव्याहताच सर्वासु सदा देवयोनिषो निर्जिताखिलदैत्यादिसयदाभिरुणश्रुत मम त्रैलोक्यमखिलं मम देवावशानुगाः यज्ञभागानं सर्वानुपासनामि पृथक् पृथक् त्रैलोक्येव रत्नानि मम वश्चान्यशेषतः तथैव च रत्नं च रत्नं देवेन्द्रवाहनम् शिरोधमतनोद्भूतमश्वरत्नममावरैः उच्चैस्तवसंज्ञन्तर्पणिपत्यसमर्पितम् गन्धर्वेषु वर्गेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां त्वां देवी लोके मन्यामहे वयम् सात्वमस्मानुपागच्छेतो नभुजोऽयम् मां वा ममानुजं वा पेशुम्भरविक्रमम् भजत्वं चञ्चलापाङ्गिरत्नभूतास्य वै यतः एतद्बुद्ध्या समालोच्य मत्परिग्रहतां व्रजा ऋषिर्वाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवते भद्रायेदं धार्यते जगत् देवी उवाच सत्यमुक्तं त्वया नात्रमिथ्या किञ्चित्तयोदितं त्रैलोक्याधिपतिशुम्भो शुम्भश्चायताशः किं तत्तत्प्रतिज्ञातं मिथ्या तत्क्रियते कथं श्रूयताल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे भविष्यति मां जित्वा किं चिरेणात्र पाणिं गृह्णातु मे लघो दूतोवाच अवलिप्ता च महिमत्वं देवी ब्रूहिमाकृतः त्रैलोक्ये कः पुमां तिष्ठेदग्रे शुम्भशुम्भयोः अन्येषापि दैत्यानां सर्वे देवानवैविधि तिष्ठन् सम्मुखे देवी पुनस्त्रीपमेका इन्द्राद्या सकला देवा तत्त्वरेषां संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रयाय सम्मुखं तात्वं गच्छमेवोक्ता पाशं शुम्भशुम्भयोः एषा कर्षणनिर्धूता गौरवामागमिष्यति देवी उवाच एवमेतद् शुम्भो शुम्भश्चापिताशः किं करोमि प्रतिज्ञा वेदनालोचिता पुरा तत्त्वं गच्छमयोक्तं तेजत् सर्वमादतः तदा चक्षुषुरेन्द्राय स च युक्तं करोत् स्वस्ति श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवीमात्म्ये पञ्चमः जगदम्बार्पणमस्तु ओं ऋषिरुवाच इत्याकर्ण्यवचो देव्या सदोषो मृषपूरितः तस्य दूतस्य तद्वाक्यमाकर्ण्या सदार्थतः सक्रोधप्राधैत्यानामधिपं धूम्रलोचनं हे धूम्रलोचनाशुत्वं ससैन्यपरिवारितः तामाने बलादुष्टां केशा कृष्णविह्वलां तत्परित्राणः कश्चिदिवो तिष्ठते परः हन्तव्यो रोवापेक्षो गन्धर्वैव वा ऋषिरुवाच येनाज्ञप्तत्वदशीघ्रं तदैत्यो धूम्रलोचनः षष्ट्या सहस्राणां सुराणां दुतं व्ययो ततो बलान्नयामे शकेशा क्षणविक्वलां देव्युवाच दैत्येश्वरेण प्रेतो बलवान् बलसंवृतः बलान्नेति मामेयं ततः किं ते करोम्यहं ऋषिरुवाच इत्युक्तस्तोऽपि धावत्तां सुरो धूम्रलोचनः हुङ्कारेण भस्मसा चकाराम्बिका तदा अथ क्रुद्धं महासैन्यसुराणां तथाम्बिका अवर्षदायके तीक्ष्णिरता शक्तिबलश्वदैः ततो दुतर्षः कोपागत्वा नादं सुवैरवम् कपादासुरसेनायां सिंहो देव्या स्ववाहनः काञ्चित्करप्रहारेण दैत्यानास्तेन चापरान् आक्रान्त्या चाधरेणान्याञ्जघान समासुरान् केषाञ्चित् पाठयामास नखैः कोष्ठानि केसरी तथा तलप्रहारेण शिरांसि गतवान् पृथक् विच्छिन्न शिरसः कृतास्तेन तथा परे कवौ च विदुरङ्कोष्ठान्येषां सतकेसरः क्षणे तद्बलं सर्वं क्षयं नीतमात्मना तेन केसरेण देव्या वाहनेनातिकोपिना बलं च क्षेतं कृष्णं देवी केसरेण ततः सुकोपैत्याधिपति शुम्भः प्रस्फुरिताधरः आज्ञापयामास तौ चण्डमुण्डो महासुरौ ये चण्डये मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छत गत्वा च साधमान्येतां लघु तदा शेषायुधैः सर्वैरसुरैः निहन्यतां तस्यामतायां दुष्टायां शिवे च निपायते शीघ्रमागम्यतां बद्ध्वा गृहीत्वा तामथाम्बिकां स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवीमात्म्ये षष्ठः श्रीजगदम्बार्पणमस्तु ओं ऋषिरुवाच आज्ञप्तास्ते तो दैत्या चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेतायुरभ्युद्युदायुधाः चतुषुत्ते तो देवीमिषद्वासामिव स्थितां शैवस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा तां समादातुमुद्यमं चक्रुद्यताः आकृष्टचापासरा तथा नेदस्तमीपाः
ततः कोपं कोपेन चास्यावदनमशीर्णभूत्तदा भृगुटीकटिलात्तस्याललाटफलकादुतं कालीकरालवदना निष्कान्तासिपाशिनी विचित्रखट्वाङ्गधराद्रमालाविभूषणा दीपिचर्मपरीधानायुष्कमांसातिभैरवा अतिविस्तारवदना जिह्वालर्णभीषणा निमग्नारक्तनयना नादाभूतदिङ्मुखा सावेगेन विपरीताघातेन्द्री महासुरान् सैन्यदत्तसुरारेणाभक्षेति तद्बलम् आश्रिग्राहाङ्कुशग्राह योधघण्टा समन्वितान् तथैव योधं तुरगैरथं सारथिना सह निक्षिप्य वक्ते दशनैश्चर्वयन्त्यति भैरवम् एकं जग्राकेशे सुग्रीवायामतचापरम् अदेनाक्रम्य चैवान्यमरसान्यमत्वोतेत् तैर्मुक्तानि च शस्त्राणि महास्त्राणि तथासुरैः मुखेन जग्रारुषादशनेन मतितान्यपि बलिनां तद्बलं सर्वमसुराणां दुरात्मनां ममर्दापक्षेच्चान्यान्याश्च ताडयत्तदा असिनानेता केचित् कैचित् कट्वाङ्गताडिता जग्मुनिविनाशमसुराजन्ताग्राभ्येतास्तथा क्षणे तद्बलं सर्वमसुराणां निपायितं दृष्ट्वा चण्डो विदुद्रावतां काले मतिभीषणा शरवर्षैर्महाभीमे भीमाक्षीं तामासुरः छादयामास चक्रैश्च मुण्डः सहस्रशः तानि चक्राणि अनेकानि विशमानानि तन्मुखं कवूर्यथार्कबिम्बानि उभुः निकनोदरं ततो जहासा दृष्टा भीमं भैरवनादिनी काली करालवदना दुर्दशनोज्ज्वला उत्थाय च महाशिवं देवी चण्डवधावता हीत्वा च केशेषु शिरस्ते नासिनच्छिनत् तमप्यपाते धूमो सा खड्गाभ्येतं वृषा हतशेषं ततस्तैन्यं दृष्ट्वा चण्डनिपायितं मुण्डं च सुमहावीर्यं दिशो भेजे भयातुरं शिरश्चण्डस्य काले च गृहीत्वा मुण्डमेव च कः प्रचण्डाष्टः संश्रोभ्यचण्डिकाम् मया तवात्रोपोर्तो चण्डमुण्डो महापशो युद्धयज्ञे स्वयं शुम्भं निशुम्भं च निश्यसि ऋषिरुवाच तावानीतौ ततो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीं कल्याणिरहितं चण्डिकावचः तस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डे च तो लोके ख्याता देवी भविष्यसि स्वस्ति श्रीमार्कण्डे पुराणे सूर्यसावर्णिके वनोन्तरे श्रीदेवमात्मे सप्तमः जगम्बार्पणमस्तु चण्डे च नीते दैत्ये मुण्डे च निपायिते बहुले च सैन्ये शुकेते सुरेश्वरः ततः कोपपराधीन चेता शुम्भप्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामायुदेशः अद्य सर्वबले दैत्या षडशीतिर्दायुधाः कम्बोनां चतुराशीतिर्निर्यान् स्वबलैरुताः कोटिवीर्याणि पञ्चादशसुराणां कुलानि वै शतं कुलानि धूम्राणां निर्गच्छन्तु माज्ञया कालकादुर्दामोर्याः कालिकेया तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया दुरिता मम इत्याज्ञाप्यासुरपति शुम्भो भैरवशासनः नित्यगामहासैन्यसहस्रविर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणं शासने पूरयामास धरणी गगनान्तरं नादाबुद्धिमुखा निनादैर्भीषणे काले जिज्ञे विस्तारितानना तं निनादौ पश्यत्यैते सैन्ये चतुर्दिशं देवे सिंह तथा काले सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय दुर्द्विषां भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश विष्णूनां तथेन्द्रस्य शक्तयः शरीरेभ्यो निष्क्रम्य तद्रूपै चण्डिकामयोः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेवी तच्छक्तिरसुरान् योद्धुमायौ हंसयुक्तमानाग्रे साक्षिसूत्रकमण्डलो अयाता ब्रह्मणशक्तिर्ब्रह्माणीति विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महायुवलया प्राप्ता चन्दरेका विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्यायो दैत्यानम्बिका वरूपिणी तथैव विष्णवी शक्तिर्गरुडा परिसंस्थिता शङ्खचक्रगदाशार्ङ्गहस्ता विपाययो यज्ञवाराहमतुलं रूपं या बिभ्रतोरेः शक्तिसाप्यायो तत्र वाराही बिभ्रतीतनुम् प्राप्ता तत्र डाक्षे वृक्षनक्षत्रसंवतिः वज्रहस्ता तैवेन्द्रियगजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा तत्रैव सा ततः परिवृता सा विरीशानो देवशक्तिभिः हन्यन्तां सराशीघ्रमोपीत्याह चण्डिकां ततो देवी शरीरात् विनिष्कान्तासि भीषणा चण्डिका शक्तिरत्युग्रा शिवाशतनिनादिनी सा च हदुमृट्टनमीशानपराजिता दूतत्वं गच्छ भगवन् पाशं शुम्भशुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवा तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्दो लभतां देवा सन्तो विर्भुजः यूयं प्रयातवातारमे जीवितुमिच्छता बलावलेपा तजेद्भवन्तो युद्धकाङ्क्षिणः
तदा गच्छतृप्यन्तुमच्युवा भीतेन वः तया देव्या शिव स्वयं शिवदूतेति लोकेऽस्मिन् ततस्साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातमासुराः अमर्षा पूजिता जग्मुर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रेशशक्त्यष्टिवृष्टिभिः पवर्षुतामर्षास्तां देवीं वरारयः सा च तान् पैतान् बाणान् शूलशक्तिपरश्वथान् चिच्छेदलीलयाध्मा धनुर्मुक्तैर्महेषुभिः तस्याग्रसता काले शूलपातविदारितान् खट्वाङ्गपोहिताश्चारीन् कुचुते चरत्तदा कमण्डलजलाक्षे पादवीर्यानतौ यतः ब्रह्माणि चाक्रोचत्वयेन स्वदावति माहेश्वेतशूलेन तथा चक्रेण वैष्णवी दैत्याञ्जघान कौमार् यथा शक्त्यातिकोपिनाम् पेतुर्विदारिता पृथ्व्यां हृदरोगप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्टाग्रक्षतवक्षतः पाराहमूर्त्यान्यपदं चक्रेण च विदारिताः नखैर्विदारिताश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चाराजोनादा पूर्णदिगम्बरा चण्डाट्टहासे रसराशिवदूत्यभिदूषिताः हेतु पृथिव्यां वैतां चकादातसाददा इति मातगणं क्रुद्धं मर्दयन्तमासुरान् दृष्ट्वा विपायैर्विविधेनेषु दैवाय सैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातगणादितान् योद्धुमभ्यायो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्तस्य शरीरतः समुत्पत्ति मेदिन्यां प्रमाणो महासुरः युधे सकदा पाणीन्दशक्त्या महासुरः ततश्चैन्द्रेषु वज्रेण रक्तबीजमताडयत् पुरुषेण तस्याजुवौ सुस्रावशोणितं समुत्तत्तु ततो योधा तद्रूपा तत्पराक्रमाः यावं तपयितास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जाता तद्वीर्यबलविक्रमाः समं मातुरत्युग्रमस्वीषणं पुनश्च वातेन क्षतमशिरो यदा पवाहरक्तं पुरुषा ततो जाता सा सचः वैष्णवीतमरे चैनं चक्रेणाभिजिगानः गदया ताडयामास इन्द्रेतमुसुरेश्वरं वैष्णवीचक्रभिन्नस्त्रिपुरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्मासुरैः शक्त्या जघान कौमार्ये वाराहि तथाशिना माहेश्वरीशूलेन रक्तबीजं महासुरं तथापि गदया दैत्य सर्व एवानः कोपसमाविष्टो रक्तबीजो महासुरः तस्य बहुधा शक्तिशूलादिविर्भुवि पपादयो वै रक्तो गस्तेनासञ्चशोऽसुराः व्याप्तमासि ततो देवा भयमाजग्मुरुत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्रासत्वरा उवाच कालीं चामुण्डे विस्तीर्णमुदनं कुरु मत्स्यस्रवा सम्भूतान् रक्तबिन्दोर्महासुरान् रक्तबिन्दो प्रतीचत्वं वक्त्रेणानेन वेगिना भक्षयन्ति च रणे दत्पन्नान् महासुरान् एवमेष क्षयन् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमाणास्त्वया चोग्राचोत्पत्स्यन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो सा वाजघानात् गदया तत्चण्डिकां रचयास्या वेदनां चक्रे गदा पातोल्पिकामपि तस्य देहात् बहुसुस्रावशोणितं यतस्तदत्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता ये स्याक्तपातान् महासुराः तांश्चक्रादात चामुण्डा पपोतस्य शोणितं जघान रक्तबीजं तं चामुण्डा पीतशोणितं तवपातमयी पृष्ठे शतसङ्गसमातः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलोमापुस्तेषा नृपा तेषां मातगणो जातो नरत्ता सृङ्मदोद्धतः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे सत्सर्पणमस्तु ॐ राजोवाच विचित्रविदमाख्यातं भगवन् भवता मम देव्या चैतमाहात्म्यं रक्तबीजवधाशितं भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजनिपादिते चकार शुम्भोत्कर्म शुम्भश्चातिकोपनः चकार कोपमुतलं रक्तबीजनिपादिते शुम्भासुरो शुम्भश्च तेष्वन्येषु चाहवे अन्यमानं महासैन्यं विलोक्यामर्षमुद्वहन् अभ्यधावन्यशुम्भोऽथ मुख्यया ससेनया तस्याग्रतस्ता पृष्ठे पाशयोश्च महासुराः सन्दष्टौष्टपुटाः क्रुद्धाः हन्तुं देवीमुपाययोः आजगाम महावीर्य शुम्भोऽपि सबलेर्वृतः निहन्तुं चण्डिकां कोपात् गत्वा युद्धन्तु मातृभिः ततो युद्धमती वासीत् देव्या शुम्भशुम्भयोः शरवर्षमतीवोग्रं मेघयोरिव वर्षतोः चिच्छेदास्तां चरास्ताभ्यां चण्डिकाश्चरोत्करैः ताडयामास चाङ्गेषु शस्त्रौघैरसुरेश्वरौ निशुम्भो निहितं खड्गं चर्मचादाय सुप्रभम् अताडयन्मूर्तिसिंहं देव्या वाहनमुत्तमम् ताडिते वाहने देवी क्षप्रेणासिमुत्तमम् निशुम्भश्च चिच्छेद चर्मचाप्यष्टचन्द्रकम्